यत्रास्ति मोक्षो नहि तत्र भोगो यत्रास्ति भोगो नहि तत्र मोक्षः श्री सुंदरी सेवन तत्पराणाम् मोक्षश्च भोगश्च परस्थवेव। छात्रा सुखिया रसिका भवतां सर्वेषां अहम् सागरः दवे स्वागतं करोमि। संस्कृत भाषा मधुरा भाषा दिव्या भाषा च एवं च दैनंदिन जीवने यथा गुर्जर भाषा हिंदी भाषा वयं वक्तुं शक्नुमः अनेन रीत्या संस्कृत भाषा अपि अतीव सरला मधुरा च। आगच्छन्तु अहम् अधुना एकां वार्तां कथयामि। वार्तां भवतः रोचते वा? आगच्छन्तु अहम् अधुना एकां वार्तां कथयामि। वार्तायाः नाम चतुरः काकः। गुर्जर भाषायां यथा चतुर काकः वयं पठितवन्तः अनेन रीत्या संस्कृत भाषायां द्रक्ष्यामः। एकं वनम् अस्ति, वने बहवः वृक्षाः सन्ति, एवं च वृक्षे एकः काकः वसति। काकः वायसः। एकदा काकः उड्डयति, गगने उड्डयति, एवं च अतीव तृषातुरः भवति। तृषातुरः काकः जलः अन्वेषणार्थम् इतः गच्छति, इतः उड्डयति, ततः उड्डयति, किन्तु जलं न प्राप्तवान्। वने काकः एकं घटं पश्यति, घटं कुम्भम्। एवं घटं दृष्ट्वा काकः अतीव प्रसन्नः भवति। तत्पश्चात् एषः काकः घटे उपविशति, एवं च घटे पश्यति, किन्तु आश्चर्ययुक्तः भवति। कथम् आश्चर्ययुक्तः भवति? घटे जलं किञ्चिदस्ति, किञ्चित् थोड़ुक् घटे जलं किञ्चिदस्ति। अतः पुनः काकः चिन्तातुरः भवति, केन रीत्या अहं जलं प्राप्तवान् इति विचारस्य सततं सः विचारयति। किन्तु काकः चतुरः अस्ति, अतः काकः घटसमीपे बहवः पाषाणखण्डानि सन्ति। पाषाणखण्डानि, एतानि पाषाणखण्डानि सन्ति घटसमीपे बहवः बहूनि पाषाणखण्डानि सन्ति। काकः किं करोति? एकं पाषाणखण्डम् आनयति, एवं च घटे क्षिपति। एकं पाषाणखण्डम् आनयति, घटे क्षिपति। अनेन रीत्या जलं शनैः शनैः, धीमे धीमे, शनैः शनैः जलम् उपरि आगच्छति, एवं च काकः जलं पिबति, एवं च तस्य तृषा शान्ता भवति। अतः कथयतु मह्यं छात्राः, काकः चतुरः वा? आम् चतुरः। एवं च यदि जीवने कोऽपि बाधा आगच्छति, पीडा आगच्छति, कष्टम् आगच्छति, एवं च तस्य प्रतिबोधनार्थं, तस्य रक्षणार्थं वयं यदि उद्यमं करोमि तदा अवश्यं सफलता वयं प्राप्नुमः। अतः संस्कृत सुभाषिते कथितमस्ति यत् उद्यमः साहसं, धैर्यं, बुद्धिः, शक्तिः, पराक्रमः, षडेते यत्र वर्तन्ते तत्र देवः सहायकृत्।
यदि कोऽपि कार्यम् उद्यमेन वयं कुर्मः तदा अवश्यं सफलता वयम् अनुभवामः प्राप्नुमः। आगच्छन्तु, पुनः मिलामः। नमो नमः।